अस्याम ईपीजी पाठशाला कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतम्। डॉक्टर शत्रुघ्न पाणिग्राही नाम्नाहम् अधुना श्री सोमनाथ संस्कृत विश्वविद्यालये अनुस्नातक वेद विभागे सहायक आचार्य पदव्यां कार्यरतोऽस्मि। अधुना संयोगवशात् वेद वेदांग संकायस्य अध्यक्षस्मि। अग्निवायुरविभ्यस्तु त्रयं ब्रह्म सनातनं दुदोः यज्ञसिद्ध्यर्थं ऋग्यजुः सामलक्षणम् इति वचनानुसारं ज्ञायते वेदः भवति यज्ञप्रधानः। यज्ञ संपादनार्थम एव वेदस्य आविर्भावः। अतः यज्ञ संपादनम् इत्युक्ते ब्रह्म संपादनम् इति कथ्यते। श्रूयते यज्ञो वै श्रेष्ठतमः कर्म। अत्र यज्ञो वै श्रेष्ठतमः कर्म इत्युक्ते कर्म संपादनं नाम ब्रह्म संपादनं। ब्रह्म इत्युक्ते प्रजापतिः। एषो वै प्रत्यक्षं ब्रह्म यत् प्रजापतिः। पुनश्च श्रूयते यज्ञो वै विष्णुः, अर्थात यज्ञ संपादनेन एव तत्र जगतः पालनं भवति, रक्षणं भवति, सृष्टेः उत्पत्तिर्भवति। अतः श्रूयते दशपूर्णमासाभ्यम् अस्य जगतः सृष्टिर्भवति। अतः कथ्यते अग्निसोमात्मकं यगते इति। अतः प्रजापतिः यज्ञं संपादयित्वा प्रजान् सृष्ट्वा प्रजाभ्यः कथयति त्वमपि प्रजावान् भव, अर्थात यज्ञं कुरु। श्रीमद्भगवद्गीतायां भगवता श्रीकृष्णेना अपि प्रोक्तं सः यज्ञः प्रजा सृष्ट्वा पुरोवाचः प्रजापतिः अनेन प्रसविष्यध्वं मे सवस्त्विष्टकामधुक्। तत्र यज्ञ इत्युक्ते यागः नाम त्यागः। यदा त्यागः भवति तदा यागः भवति। किं भवति त्याग, कथं भवति, कम् उद्दिश्य? यज्ञकर्मणि देवतायाः प्राधान्यं वर्तते। अत्र देवान् उद्दिश्य हवि प्रदीयते। देवान् उद्दिश्य हवि प्रदीयते चेत् तद् यागः इति कथ्यते। अत्र यज्ञकर्मणि ये देवाः भवन्ति ते बहुविधाः देवाः भवन्ति। तत्र केचन चेतनरूपाः देवाः सन्ति, केचन अचेतनरूपाः देवाः सन्ति। एतेषु देवेषु अन्तरिक्षलोकस्य देवः पर्जन्यदेवः तस्य आवाहनार्थं जीवपुरुषः स्तुतिं करोति। अपि च तस्य आवाहनार्थे अन्ये ये जीवाः सन्ति मण्डूकादयः तेषामपि आवाहनं जीवपुरुषः करोति। किमर्थम् इत्युक्ते तत्र श्रूयते यत् अनावृष्टिसमये मण्डूकसूक्तस्य पाठं भवति। मण्डूकसूक्तस्य पाठं किमर्थं भवति इति प्रश्ने यतोहि मण्डूकः वर्षं यावत् बिलेषु स्थित्वा तपस्यां कृत्वा पर्जन्यदेवम् आह्वयति। अतः पर्जन्यदेवम् आवाहनं कृत्वा मण्डूकः अस्माकं जीवानां हितसाधनं करोति। तदर्थमेव सः अपि स्तुतियोग्यः भवति।
यतोहि इतः पूर्वं मया उक्तं यः किमपि अपरेभ्यः ददाति सः एव देवः भवति। सः जीवः भवतु अजीवः भवतु प्रकृतिः भवतु निर्जीवः भवतु, परन्तु सर्वत्र देवसत्ता विद्यते। अत्रापि मण्डूकस्य स्तुतिः देवत्वेन भवति। अतः मण्डूकदेवं स्तुत्वा ऋषिः कथयति, हे मण्डूकः, त्वं वृष्टिदेवम् आवाहयतु, अस्माकं कृते धनं बलं शक्तिं च प्रयच्छतु। अत्र अस्मिन् सूक्ते उपमालङ्कारदृष्ट्या सांस्कृतिकदृष्ट्या विचारदृष्ट्या बहूनि तत्त्वानि सन्निविष्टानि सन्ति। तत्र कथं मण्डूकः तप आचरति, वेदाध्ययवत् गर्जनं करोति, पुनश्च कथं मण्डूकः स्वकीय बन्धुभिः सह सखाभिः सह क्रीडां करोति। सर्वं खल्विदं ब्रह्मेति छान्दोग्योपनिषदि श्रूयते। अनेन न्यायेन जीव अपि ब्रह्मणः अचिद्यंशः। यथा ब्रह्म नितरां कल्याणमयं तथैव जीवेन प्रयतव्यं। जीवः केवलं प्रार्थनया एतस्मिन् प्रवृत्तिमार्गे गन्तुं पारयति। अतः इयं सृष्टिः नानाविधैः कर्मव्यापारैः व्यापृतः। एवं भूतायाः सृष्टेः सञ्चालनार्थं देवताः अपि अनेकाः भवन्ति। तेषु केचन जीवाः अपि देवतावत् स्तूयन्ते। अस्मिन् सूक्ते जीवरूपक मण्डूकस्य स्तुतिर्भवति। अस्य सूक्तस्य देवता मण्डूकः, मन्त्रद्रष्टा ऋषिः वसिष्ठः। अस्मिन् सूक्ते 10 मन्त्राः सन्ति। निरुक्तग्रन्थे श्रूयते, वसिष्ठो वर्षकाः पर्जन्यं तुष्टवा पर्जन्यं तुष्टाव तं मण्डूका अन्वमोदन्त स मण्डूकान् अनुमोदनमानान् दृष्ट्वा तुष्टाव इति। मण्डूका मज्जुका मज्जनान् मदतेर्वा मोदतिर्कर्मणो मन्दतेर्वा तृप्तिकर्मणो मण्डयतेरिति व्याकरण। मण्ड एषामेको इति वा मण्डो मदेर्वा मुदेर्वा तेषामेषा भवति इति निरुक्ते श्रूयते। वृष्टिकामनार्थं वृष्टिकामनां कृत्वा वसिष्ठ ऋषिः पर्जन्यस्य स्तुतिं करोति। वृष्टिकामनां कृत्वा वसिष्ठ ऋषिः पर्जन्यस्य स्तुतिं करोति, यस्य अनुमोदनं मण्डूकेन क्रियते। अस्मिन् सूक्ते मण्डूकस्य तुलना व्रतचारिणः याज्ञिकैः सह स्वाध्यायशील वेदपाठिभिः सह क्रियते। संवत्सरसत्रात्मकं कर्म आचरन्त याज्ञिकाः एकवर्षानन्तरं दृष्टिपथे आगच्छन्ति। तथैव इमे मण्डूकाः वर्षपर्यन्तं मौनव्रतं धारयित्वा वीळेषु तिष्ठन्ति। पुनश्च यथा वेदपाठिनः छात्राः स्वाध्यायम् आचरन्ति, तथैव वर्षाकाले वृष्टिजलम् अवाप्य मण्डूकाः प्रसन्नाः भवन्ति। तथा च मण्डूकेषु एकः कश्चित् तथैव अन्यः अपरम् एकोपि अपरं गृह्णाति। गुरोः अनुकरणं यथा छात्रः करोति, तथैव कश्चित् एकः मण्डूकः अन्यस्य मण्डूकस्य वाचम् अनुसरति। देवनियमम् अनुपालयन्तः इमे मण्डूकाः वर्षाकाले एव प्रादुर्भवन्ति, न तु अन्यस्मिन् काले। यथा देवाः जनेभ्यः धनं प्रयच्छन्ति, तथैव मण्डूकदेवाः अपि धनमायुः यशः बलं च प्रजाभ्यः वितरन्ति। अतः जीवपुरुषोऽपि मण्डूकदेवस्य स्तुतिं करोति। अत्र मण्डूकसूक्तस्य प्रथममन्त्रः। संवत्सरं शशयाना ब्राह्मणा व्रतचारिणः वाचं पर्जन्यजिन्वितां प्रमण्डूका अवादिषुः। पदपाठः। संवत्सरं शशयानः ब्राह्मणाः व्रतचारिणः वाचं पर्जन्यजिन्वितां प्रमण्डूकाः अवादिषु। अन्वयः। व्रतचारिणः ब्राह्मणाः संवत्सरं
शशयानाः मंडूकाः पर्जन्यजिन्वितां वाचं प्र अबादिषु। पदार्थः व्रतचारिणः व्रतम् अनुचरणशीलाः ब्राह्मणाः लुप्तोपमा एतत् अर्थात ब्राह्मण बालका इव इति तात्पर्यं भवति। संवत्सरम् अर्थात वर्ष पर्यन्तं शशयानाः शयनशीलाः संवत्सर पर्यन्तं सुप्ता इव बिलेषु स्थिताः एते मंडूकाः। दर्दुराः मंडूकाः नाम दर्दुराः पर्जन्य जिन्वितां पर्जन्य प्रेरितां यया वाचा पर्जन्यः प्रीतो भवति तादृशी वाचं नाम शब्दं प्रवादिषुः प्रवदन्ति प्रकृष्टेन वदन्ति। व्याख्या इमे शब्दायमानाः मंडूकाः वर्षं पर्यन्तं मन्ये वृष्ट्यर्थं मौनव्रतं संवत्सराख्यं वा कर्माचरन्तः स्थिताश्च मौनम् आश्रित्य विलेषु तिष्ठन्ति। अद्य वर्ष ऋतौ पर्जन्यचोदिताः सन्तः प्रकृष्टं शब्दं तथैव कुर्वन्ति यथा वेदपाठिनो ब्राह्मणाः स्वाध्यायं कुर्वन्ति। अत्र द्वितीयो मन्त्रः दिव्या आपो अभि यदेनमायन् धृतिं न शुष्कं सरसि शयानं गवामह न मायुर्वच्छिनीनां मंडूकानां वग्नुरत्रा समेति। पदपाठः दिव्याः आपः अभि यत् एनम् आयन् धृतिं न शुष्कं सरसि इति शयानं गवाम् अह न मायुः वच्छिनीनां मंडूकानां वग्नुः अत्र साम इति। अन्वयः दिव्यः आपः धृतिं न शुष्कं सरसि शयानं एनं यत् अभियायन् अह अत्र वच्छिनीनां मंडूकानां वग्नुः समेति। पदार्थः दिव्यः दिविभवाः दिव्याः आपः नाम जलम वृष्ट्यापः वा धृतिं न शुष्कं धृतिमिव निरसं जलपात्रमिव निरसं सरसि सरस्यां महत्सरः इति सायणः शयानं निवसन्तं निर्जले घर्मकाले शयानम् एनं मंडूकगणं यत् नाम यदा अभिआयन् अभिगच्छन्ति तदा अह आश्चर्यं पादपूर्वक निपातो वा अत्र अस्मिन् काले अस्मिन् वर्षणे पर्जन्ये वा वच्छिनीनां वत्सयुक्तानां गवां मंडूकानां वग्नुः मंडूकानां शब्दः समेति संगच्छते। व्याख्या वर्ष ऋतौ इमे मंडूकाः शरस्यां निश्चलाः तिष्ठन्ति। इमे मंडूकाः मन्ये शुष्कचर्म भाण्डमिव निरसे जलाशये निवसन्तः शिथिलायनमाना दरीदृश्यन्ते परन्तु यदा वर्षाजलानि तेषु पतन्ति तदा सहस्यैव ते शब्दायन्ते। यदा सायंकाले वनात् आगमनानन्तरं वत्सैः संयुक्ताः गावः शब्दायन्ते तदा कोशालायां महान् घोषोपजायते। तद्वत् वर्षाकालेऽपि मंडूकाः वर्षाजलमवाप्य शब्दायन्ते। तृतीयो मंत्रः यदि मेनाम् उषतो अभ्यवर्षिते तृष्यावतः पावृष्यागतायाम् अक्षलीकृत्या पितरं न पुत्रो अन्यो अन्यमोपवदन्तमेति। पदपाठः यत् इम् एनाम् उषतः अभि अवर्षित् तृष्यावतः प्रावृषि आगतायाम् अक्षलीकृत्य पितरं न पुत्रः अन्यः अन्यम् उपवदतम् एति। अन्वयः उषतः तृष्यावतः एनान् पावृषि आगतायां यत् इम् अभि अवर्षित् अन्यः अक्षलीकृत्य वदन्तम् अन्यम् उपयेति पुत्रः पितरं न। पदार्थः उषतः जलं कामयमानाः तृष्यावतः तृष्णावतः एनान् मंडूकान् पावृषि वर्ष ऋतौ आगतायां यत् नाम यदा इम् इमिति पादपूरणो निपातः अभिवर्षिति जलैः अभिषिञ्चति तदा अन्यः अन्य कश्चित् मंडूकः अक्षलीकृत्य अक्षलेति शब्दानुकरणं कृत्वा वदन्तं शब्दम् उच्चारयन्तम् अन्यम् अपरम् अपएति उपयाति। कथं पुत्रः पितरं न यथा कश्चित् पुत्रः किंचित् स्नेह संवादसूचकम् अक्षरम् इति शब्दं कुर्वन् पितरं सहजतया प्रयाति तथैव
एकः मण्डूकः शब्दानुकरणं कृत्वा उपगच्छति। व्याख्या यदा दिव्या आपः एनान् शुष्कशरीरान् जलकामयमानान् मण्डूकान् अभिषिञ्चन्ति तदा अक्खळ इति शब्दानुकरणं कृत्वा एकः मण्डूकः अपरं शब्दायन्तं मण्डूकं तथैव उपैति तथैव ग्रहणं करोति यथा पुत्रः पितरम् उपगच्छति। चतुर्थमन्त्रः अन्यो अन्यमनो गृह्णात्ये नोरपां प्रसर्गे यदमन्दि शातां मण्डूको यदभिवृष्टः कनिष्कन् प्रश्ने संपृक्ते हरितेन वाचं। पदपाठः अन्यः अन्यम् अनो गृह्णाति एनोः अपां प्रसर्गे यत् अमन्दिशातां मण्डूकः यत् अभिवृष्टः कनिष्कन् प्रश्निः संपृक्ते हरितेन वाचम्। अन्वयः अपां प्रसर्गे यत् अमन्दिशाताम् एनोः अन्यः अन्यम् अनुगृह्णाति यत् अभिवृष्टः कनिष्कन् प्रश्निः मण्डूकः हरितेन वाचं संपृक्ते। पदार्थः अपां प्रसर्गे वर्ष ऋतौ जलवर्षणे जलाभिप्लवे यत् यदा अमन्दिशातां हृष्टावभूताम् एनोः अनयोः द्वयोः मण्डूकयोः अन्यः नाम एकतरः अन्यम् अपरं मण्डूकम् अनुगृह्णाति। गृह्णाति समीपे गत्वा इति भावः। यत् यदा अभिवृष्टः पर्जन्यदेवेन अभिषिक्तः सन् सः मण्डूकः कनिष्कन् नाम भृशम् उत्प्लवनं कुर्वन् पृश्निः नाम पृश्निवर्णः चित्ररूपो वा मण्डूकः मण्डूकः नाम दर्दुरः हरितेन अर्थात् हरितिवर्णेन अपरेण मण्डूकेन वाचं नाम वाणीं संपृक्ते योजयति सम्मिश्रयति वा। व्याख्या यदा वर्ष ऋतौ मेघो वर्षति तदा मण्डूकाः आनन्दम् अनुभवन्तः समूहे बद्धा भवन्ति। यया द्वौ मण्डूकौ हृष्टौ भवतः तदा अनयोः एकः अपरं गृह्णाति। तथा च वर्षाजलेन स्नातः चित्रवर्णः मण्डूकः प्रसन्नं भूत्वा उत्प्लवनं कुर्वन् हरितवर्णेन अन्येन मण्डूकेन वाचं योजयति। ते मण्डूकाः परस्परं क्रीडन्ति उत्प्लवनं च कुर्वन्तो हि वर्षकालानुसारं गीतं स्वभाषायां गायन्ति इति भावः। पंचममन्त्रः यदेषामन्यो अन्यस्य वाचं साक्तस्येव वदति शिक्ष्यमाणः सर्वं तदेषां समृद्धेव पर्व जच्छुवाचो वदथ न ध्यप्सु। पदपाठः यत् येषाम् अन्यः अन्यस्य वाचं साक्तस्य इव वदति शिक्ष्यमाणः सर्वं तत् येषां समृद्धा इव पर्व यत् सुवाचः वदथन अधि अप्सु। अन्वयः यत् येषाम् अन्यः अन्यस्य वाचं शिक्ष्यमाणः साक्तस्य इव वदति यत् सुवाचः अप्सु अधिवदथन् तत् येषां सर्वं पर्व समृद्धा इव भवति। पदार्थः यत् नाम यदा येषां मण्डूकानां मध्ये अन्यः कश्चित् एकः अन्यस्य वाचं अपरस्य वाणीं शिक्ष्यमाणः साक्तस्य शक्तिमतः शिक्षकस्य इव सदृशं वाचं वदति वदति नाम वाचं वदति तथा कस्यचित् समर्थस्य गुरोः वाचं सम्यक्तया शिष्यनुकुर्वन् वदति तथैव एकस्य मण्डूकस्य वाचं अनुकरोति अपरो मण्डूकः। यत् नाम यदा सुवाचः शोभनवाचः शोभनशब्दं वा अप्सु नाम जलेषु अधिवदथन् शोभनं शब्दं वक्तुं शिलाः यूयं शब्दं कुरुत तत् तदा युष्माकं येषां सर्वेषां मण्डूकानां सर्वं पर्व नाम सर्वं शरीरं समृद्धा इव अर्थात् समृद्धमिव भवति। अत्र व्याख्या भवति हे मण्डूकाः युष्माकं मध्ये एकः अपरस्य वाचं तथा अनुकरोति यथा शिक्षां गृह्णन् शिष्यः सर्वज्ञानसमर्थस्य शिक्षकस्य वाचं अनुवदति। पुनश्च यदा यूयं सर्वे वृष्टिजलोपरि प्लवन्तः शब्दं कुरुथ तदा युष्माकं सम्पूर्णं शरीरं समृद्धमिव भवति। षष्ठमन्त्रः गोमायुरेको अजमायुरेकः प्रश्नेरेको हरति एक येषां
समानं नाम बिभ्रतो विरूपाः पुरुत्र वाचं पिपीशुर्वदन्तः। पदपाठः गोमायुः एकः, अजमायुः एकः, वृष्णिः एकः, हरितः एकः, येषां समानं नाम बिभ्रतः विरूपाः पुरुत्रा वाचं पिपीशुः वदन्तः। अन्वयः येषाम् एकः गोवायुः, एकः अजमायुः, एकः वृष्णिः, एकः हरितः, विरूपाः समानं नाम बिभ्रतः पुरुत्रा वाचं वदन्तः पिपीशुः। पदार्थः येषां नाम येषां वर्षाभुवां दद्दुराणां, दद्दुरेषु वा एकः, अन्यो वर्गः गोमायुः। गोमायु शब्द इव शब्दो यस्य सः, अर्थात गोः शब्द इव शब्द प्रकाशको भवति। एकः मंडूकः, एकः नाम मंडूकानाम् अपरस्य वर्गः अजमायुः, अर्थात अज शब्द तुल्यं शब्दं करोति। एकः वृष्णिः, अर्थात मंडूकानाम् एको वर्गः चित्रवर्णः वृष्णिवर्णो वा। एकः हरितः, मंडूकानाम् एकः वर्गः हरितवर्णस्वरूपो वा। परन्तु विरूपाः विविधस्वरूपाः एते मंडूकाः समानं नाम बिभ्रतः, अर्थात एकमेव मंडूका इति नाम धारयन्तः पुरुत्रा बहुषु स्थानेषु क्षेत्रेषु च वाचं वदन्तः शब्दं कुर्वन्तः पिपीशुः प्रादुर्भूताः जायन्ते। व्याख्या भवति येषां मंडूकानां मध्ये एकः गौरीव शब्दं करोति, अपरः अजा इव शब्दायते, एकः वृष्णिवर्णः भवति, एकः हरितवर्णः अस्ति, परन्तु इमे स्वरूपतो भिन्नः, अपि च एकः एव मंडूकः इति नाम धारयन्तः विविधेषु प्रदेशेषु समानमेव शब्दं कुर्वन्तः प्रादुर्भवन्ति इति अर्थः। सप्तमः मंत्रः ब्राह्मणासो अतिरात्रे न सोमे सरो न पूर्णमभितो वदन्तः संवत्सरस्य ततः परिष्ठ यन्मण्डूकाः प्रावृषीणं बभूव। पदपाठः ब्राह्मणासः अतिरात्रे न सोमे सरः न पूर्णम् अभितः वदन्तः संवत्सरस्य तत् अहरिति परिस्थ यत् मण्डूकाः पावृषीणं बभूव। अन्वयः अतिरात्रे सोमे ब्राह्मणासः न मंडूकाः न पूर्णं सरः अभितः वदन्तः संवत्सरस्य तत् अहः परिष्ठ यत् पावृषीणं बभूव। पदार्थः अतिरात्रे अर्थात अतिरात्राख्ये नाम यागे सोमे सोमयागे ब्राह्मणासः विप्राः ऋत्विजः वा न इव उपमार्थः मंडूकाः दर्दुराः न सम्प्रति द्वितीयो न शब्दात् सम्प्रति अर्थे पूर्णं सरः अर्थात तडागम संपूर्णं तडागम अभितः सर्वतः तिष्ठन्तः वदन्तः रात्रौ शब्दं कुर्वाणाः संवत्सरस्य तत् अहः संवत्सराख्य यज्ञस्य गवामयनाख्यस्य यज्ञस्य तद्दिनं परिष्ठः नाम परितस्तिष्ठतः परितस्तिष्ठथ यद् अहः पावृषेण्यं बभूव जलं वर्षति। यस्मिन् अहनि जलवर्षणं भवति तस्मिन् दिने पूर्णं सरो अभिव्याप्य क्रीडनं कुरुत यूयं सर्व इति भावः। व्याख्या भवति यथा अतिरात्र नामके यज्ञे सोमयागे च ब्राह्मणाः कर्मकाण्ड सम्बन्धान् मन्त्रान् उच्चारयन्तः संवत्सराख्यस्य वा सत्रजागस्य दिने यज्ञशालां परितः तिष्ठन्ति तथैव हे मण्डूकाः यूयमपि सम्प्रति मन्ये पावृट्काले जलपूर्णं सरोभितः तट्टरायमानः तिष्ठत। अष्टममन्त्रः ब्राह्मणासः सोमिनो वाचमक्रत ब्रह्म कृण्वन्तः परिवत्सरीणम् अध्वर्यवो घर्मिणः स्विस्विदाना आविर्भवन्ति गुह्यान केचित्। पदपाठः ब्राह्मणासः सोमिनः अक्रत ब्रह्म कृण्वन्तः परिवत्सरीणम् अध्वर्यवः घर्मिणः
शिश्विदानाः आविः भवन्ति गुह्या न केचित्। अन्वयः परिवत्सरीणं ब्रह्म कृण्वन्तः सोमिनः ब्राह्मणाशः वाचम् अक्रत। घर्मिणः अध्वर्यवः न शिश्विदानाः गुह्या केचित् आविर्भवन्ति। पदार्थः परिवत्सरीणां वार्षिकं सांवत्सरिकं वा ब्रह्म स्तुतशस्त्रात्मकं वैदिकं कर्म कृण्वन्तः कुर्वन्तः सोमिनः सोमयुक्ताः सोमजागसम्पादिनः सोमाभिषवन्तो वा ब्राह्मणाशः ऋत्विजः वाचं शब्दमिव वाचं स्वयमेव अक्रत अकुर्वन् कुर्वन्ति इति भावः। घर्मिणः घर्मेण प्रवर्गेण चरन्तः। अध्वर्यवः अध्वरस्य नेतारः ऋत्विजः यजुर्वेदस्य ऋत्विक् भवत्येव अध्वर्यु न इव शिश्विदानाः सिद्धगात्राः गुह्याः घर्मकाले बीले निगूढाः केचित् केचन मण्डूकाः वर्षाकाले दृष्टिपथम् आयति इति भावः। अर्थात वर्षाकाले मण्डूकाः दृष्टिपथम् आयन्ति इति भावः। व्याख्या भवति वार्षिकं स्तोत्रशास्त्रात्मकं यज्ञं कुर्वन्तो ब्राह्मणा इव इमे मण्डूकाः शब्दं कुर्वन्ति। घर्मेण प्रवर्गेण चरन्तः अध्वरस्य नेतार ऋत्विजः इव सिद्धगात्राः घर्मकाले अभिगूढाः केचन मण्डूकाः अधुना वृष्टौ सत्यम् उत्पद्यन्ते। नवममन्त्रः देवहितिं जुगुपुर्द्वादशस्य ऋतुं नरो न प्रमिनन्त्येते संवत्सरे पावृष्यागतायां तप्ता घर्मा अश्नुवते विसर्गम। पदपाठः देवहितं देवहितिं जुगुपुः द्वादशस्य ऋतुं नरः न प्रतिमिनन्ति एते संवत्सरे प्रावृषि आगतायां तप्ता घर्माः अश्नुवते विसर्गम। अन्वयः नरः एते देवहितिं जुगुपुः द्वादशस्य ऋतुं न प्रमिनन्ति संवत्सरे पावृषि आगतायां घर्माः तप्ताः विसर्गम अश्नुवत। पदार्थः नरः इमे नेतारः एते शब्दायमानः दर्दुराः। देवहितिम् अर्थात देव विधानं नियति विधानं प्रकृतिकृतं विधानं वा प्राकृतं वा परिवर्तनं नियमं जुगुपुः सर्वदेव पालयामाशुः। अर्थात प्रकृत्याः नियमम् एते पालयन्तः तथा च द्वादशमासपर्यन्तस्य ऋतुं ऋतुचक्रं ऋतुक्रमं वा न प्रमिनन्ति अर्थात न हिंसन्ति। अतः कथनस्य अयमेव अभिप्रायः वर्तते अन्य ऋतौ ते न प्रादुर्भवन्ति न च शब्दं तथा कुर्वन्ति यथा वर्ष ऋतौ इति भावः। अर्थात वर्षा ऋतौ एव एते शब्दः कुर्वन्ति न तु अन्यस्मिन् काले। अत एव संवत्सरे उपयुक्ते संवत्सरस्य काले वर्षार्तिवती शेषः पावृषि आगतायां वर्षाकाले सम्प्राप्त एव घर्माः नाम तप्ताः घर्मः तप्ताः ग्रीष्म ऋतौ येन केन प्रकारेण निवसन्तः बिलेषु अत एव सन्तप्ताः इमे मण्डूकाः इदानीं वर्ष ऋतौ विसर्गं घर्मात् सूर्यस्य दाहात् तापाच्च मुक्तिम् अश्नुवत प्राप्नुवन्ति। व्याख्या भवति वर्षाकालस्य नेतारः एते मण्डूकाः देवनियममनुपालयन्तो नियते वर्ष ऋतौ एव प्रादुर्भवन्ति न तु अन्यस्मिन् काले। अत एव द्वादशमासात्मकस्य वर्षस्य ऋतुं न हिंसन्ति अर्थात वर्षपर्यन्तस्य ऋतुचक्रगतस्य कस्यचित् अंशस्य ऋतुविशेषं वा नातिक्रमन्ति। वर्षे पूर्णे सति वर्ष ऋतौ आगते सति नादाघे तापेन पीडिताः सम्प्रति बिलान् मोचनं प्राप्नुवन्ति। दशममन्त्रः गोमायु रदाद जमायु रदात पृश्नि रदाद धरितो नो वसुनि गवां मण्डूका ददतः शतानि सहस्रसावे प्रतिरन्त आयुः। पदपाठः
गोमायुः अदात् अजमायुः अदात् पृश्निः अदात् हरितः नः वसूनि गवां मंडूकाः ददतः शतानि सहस्रसावे प्रतिरन्ते आयुः। अन्वयः गोमायुः न वसूनि अदात् अजमायुः अदात् पृश्निः अदात् हरितः अदात् सहस्रसावे मंडूकाः गवां शतानि ददतः आयुः प्रतिरन्ते। पदार्थः गोमायुः न वसूनि अदात् गवामिव शब्दकारी मंडूकः धनानि अदात् नाम ददातु अस्मभ्यं ददातु। अजमायुः अज शब्दकारी मंडूक सान्य प्रकार को मंडूकः अदात् धनानि ददातु। तथैव पृश्निः अर्थात चित्रवर्णकः मंडूकः अदात् धनानि ददातु। हरितः हरितवर्णकः मंडूकः अस्मभ्यं वसूनि ददातु धनानि ददातु। सहस्रगावे सहस्रसंख्यकाः ओषधयः शूयन्तः उत्पद्यन्तः इति वर्षर्तुः सहस्रसावः तस्मिन् काले समुपगते मंडूकाः नाम दर्दुराः गवां शतानि धेनूनां शतानि ददतः प्रयच्छन्तो अस्मभ्यं आयुः प्रतिरन्ते आयुः अस्माकं वर्धयन्ति। व्याख्या गवामिव शब्दकारिणो मंडूकः अस्मभ्यं धनानि ददातु। अज शब्दवत् शब्दकारिणो मंडूकः धनानि ददातु। पृश्निमंडूकः धनानि ददातु। हरितमंडूकः धनानि ददातु। सहस्रसंख्यकाः औषधयः जायन्ते यस्मिन् काले तस्मिन् वर्षाकाले समुपगते सति इमे विविध प्रकारकाः मंडूकाः गवां शतानि ददतः अस्माकम् आयुः प्रवर्धयन्ति इति। अत्र अस्य सूक्तस्य निष्कर्षं भवति यत् इमे मंडूकाः वर्षाकाले एव प्रादुर्भवन्ति। देवनियमः अनुपालयन् एते 12 मासपर्यन्तं बिलेषु तिष्ठन्ति। अस्माकमपि ज्ञानं भवेत् यत् यदि इमे मंडूकाः देवनियमं परिपालयन्ति वयं मानवाः कथं पालनं न कुर्मः। अत्र देवनियमान् अनतिक्रम्य देवाः अपि अग्रे न सरन्ति। यदि देवानां कोऽपि देवः स्वनियमस्य अनुपालनं न करोति चेत् सः देवपदवाच्यो न भवति। सूर्यः अपि स्वकीय समयानुसारं चलति, समयोपि कालोपि गच्छति, परन्तु दुःखस्य विषयः वर्तते वयं मानवाः यथास्मिन् काले यत् कर्म सम्पादनीयं तत् कर्म वयं सम्पादनं कथं न कुर्मः। अतः अनेन स्पष्टं भवति यत् समयानुसारं स्वस्वकर्मणि सर्वे व्यापृताः स्युः। तथा च येन प्रकृत्याः अवरोधं भविष्यति, प्रकृतिं प्रति बाधा आगमिष्यति। परन्तु इदानीं वयं वैज्ञानिकदृष्ट्या प्रकृत्याः शोषणं कुर्मः, येन देवाः अपि विक्षुब्धाः सञ्जाताः। अतः एते देवाः ये खलु जगतः परिपालनार्थमेव तत्र सन्नद्धाः सन्ति, ते विष्णुसृष्टिं नाशयितुमपि
अग्रे सरन्ति। अतः यस्मात् कारणात् इदानीन्तने समाजेपि कुत्रचित् अनावृष्टिः भवति, कुत्रचित् बहुवृष्टिः भवति, कुत्र भूकम्पः, एतेषां सर्वेषां मुख्यकारणं किम् अस्ति? किम् अस्ति इत्युक्ते अस्माकं प्रकृतिं प्रति अनादरभावः, आदरभावः। अर्थात् यथा मण्डूकः भगवन्तं स्मरति, वर्षं यावत् बिलेषु तिष्ठति, तपस्या आचरति, तद्वत् अस्माकं सर्वेषां मानवानां धर्मः वर्तते। प्रकृत्याः नियमः पालनीयः, प्रकृत्याः प्रति प्रेमभावः पोषणं। तत्र प्रकृति प्रति अस्माकं तादृशी भावना भवेत् येन प्रकृति सुरक्षा भविष्यति, वयमपि सुरक्षितः भवामः। नमो नमः।